हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं अथ श्रीमन्नारायणीयं 32तमं दशकं मत्स्यावतारवर्णनम्। पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखात्थृतेषु वेदेष्वतित्सः किल मत्स्यरूपम्। सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयदस्तदानीं कराञ्जलौ स्वञ्ज्वलिताकृतिस्त्वम् अदृश्यतः कश्चन बालमीनः। क्षिप्तञ्जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वम्। योगप्रभावात् भवताज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पति तृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः। प्राप्ते त्वदुक्ते कनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारुण्युद्घूर्णमानः शरणय्ययौ त्वाम्। खरान् त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान्। झषाकृति योजनयक्षदीर्घां दधानमुच्चैस्तरतेजसन् त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः। आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्थूयमानो नृवरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः। कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तं वैवस्वताख्यं मनुमादधानः क्रोधात्थयग्रीवमभिद्रुतो भूः। स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन् निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनाकारपदे प्रपायाः। इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम 32तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।